सदाशिवसमारम्भां दूर्वासाचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। न किञ्चन शिवादन्यं न किञ्चन शिवात् परम्। संस्कृतभाषा भाषाणां सर्वासाम् आधारभूता मूलभूता च विद्यते। अनया भाषया देवाः व्यवहरन्ति इति कारणात् देवभाषा इति इयं भाषा कथ्यते। मत्सकाशे विद्यमानाः छात्राः अनया भाषया सम्भाषितुं प्रयत्नं कुर्वन्तः सन्ति। तेषाम् उद्यमः सफलता भवितव्या। मदीयानां छात्राणाम् एतादृश उद्यमः फलितुं भवतां सर्वेषाम् आशीः भवितव्या इति सविनयं प्रार्थयामहे। न किञ्चन शिवादन्यं न किञ्चन शिवात् परम्। ओम श्री गुरुभ्यो नमः। हरिः ओम। दयारूपिणं शुद्धदेहं दधानं भयं नाशकं वाक्पटुत्वं जयेशं शिष्यप्रियं पद्महस्तं स्मितास्यं गुरुं स्वामिनाथं भजेऽहं भजेगं। सद्गुरुचरणारविन्दाभ्यां नमः। सर्वेषां नमांसि। अद्य वयं लघुकथाम् एकं पश्यामः। कथायाः शीर्षकम् एकरूपसमस्या कथा। निरञ्जनपुरग्रामस्य साप्ताहिकवाणिज्यं प्रति आगत्य समीपग्रामस्थाः जनाः साप्ताहिके यावन्ति आवश्यकानि तानि वस्तूनि क्रीत्वा नयन्ति स्म। तस्मिन् ग्रामे एव गणेशस्य एकः आपणः आसीत्। तत्र तैलं लवणम् इत्यादीनां पाकपदार्थानां विक्रयणं भवति स्म। वीरभद्रः कश्चन धनिकः। सः सर्वाणि वस्तूनि तस्मात् आपणात् एव क्रीणाति स्म। गणेशे तस्य पूर्णविश्वासः आसीत्। सः सर्वाणि वस्तूनि तस्मात् आपणात् एव क्रीणाति स्म। अतः गणेशः यावद्धनं पृच्छति तावद्धनं प्रश्नं विना ददाति स्म। एकदा धनदानसमये तस्य समीपे एकरूप्यकस्य न्यूनता दृष्टा। तदा सः गणेशम् अवदत्, एकरूप्यकम् अग्रिमसप्ताहे स्वीकरोतु। अहं विस्मरणशीलः अस्मि, अतः भवान् एव स्मारयित्वा स्वीकरोतु तत् इत्यवदत्। गणेशः वाणिज्यनिपुणः। धनस्य दाने स्वीकरणे च तस्य कोऽपि सङ्कोचः नास्ति। अतः यदा वीरभद्रेण पुनः वस्तूनि स्वीकर्तुम् आगतः तदा गणेशः तस्मात् एव एकं रूप्यकं प्रार्थितवान्। केषांचित् दिनानाम् अनन्तरं वीरभद्रः यदा पुनः वस्तूनि स्वीकृत्य अथवा क्रीत्वा धनं च दत्त्वा गच्छन् आसीत् तदा गणेशः विनयपूर्वकम् अवदत्, हे वीरभद्रवर्य, भवतः मया एकं रूप्यकं प्राप्तव्यमस्ति इति। तत् श्रुत्वा वीरभद्रः आश्चर्यचकितः। तथापि क्षणकालं चिन्तयित्वा सः एकरूप्यकम् अयच्छत्। केचन सप्ताहाः अतीताः। तदा गणेशः पुनः अपि धनम् अपृच्छत्। वीरभद्रः यद्यपि सम्यक् स्मरति स्म यत् अहम् एतावता एव द्विवारम् एकैकं रूप्यकम् अयच्छम् अस्मि इति, तथापि सः मौनेन पुनरपि तस्मै एकं रूप्यकम् अयच्छत्। एषः क्रमः पुनः पुनः प्रवृत्तः। गणेशः प्रतिसप्ताहमपि वस्तूनां मूल्यं प्राप्य एकं रूप्यकम् अपि आधिक्येन पृच्छति स्म। वीरभद्रः प्रतिवचनं विना तत् दत्त्वा गच्छत्। गणेशस्य एषः व्यवहारः तस्मै न अरोचत। सः कदाचित् चिन्तितवान्। गणेशः लोभी अभवत्। सः पुनः पुनः विस्मरणं तु भवितुं न अर्हति। सः बुद्ध्या एव वञ्चनं कुर्वन् अस्ति। मम सज्जनत्वस्य दुर्लाभं स्वीकुर्वन् अस्ति। मया इतोपि अग्रे एतस्य प्रवृत्तिः एषा न सोढव्या इति। अतः एव यदा गणेशः पूर्वतनऋणत्वेन पुनः एकं रूप्यकम् अप्रार्थयत् तदा वीरभद्रः क्रुद्धः सन् अवदत्, भोः, अहम् एतावता एव बहुवारं भवते एकं रूप्यकम् अयच्छम् अस्मि।
इतोपि कतिवारं दातव्यं स्यात् इति न ज्ञाने इत्यवदत्। 1 रूप्यकं प्रत्यर्पितम् अस्ति एव इति सम्यक् स्मरन् अपि भवान् किमर्थं यदा यदा मया धनं याचितं तदा सर्वदा तत् अयच्छत् इति पृष्टवान्। वीरभद्रः क्षणकालं चिन्तयित्वा गणेशस्य मुखं दृष्ट्वा हसन् अवदत्, मम धनप्रत्यर्पणानन्तरं यदा भवान् प्रथमवारं धनम् अपृच्छत् तदा मया चिन्तितं यत् प्रायः अहमेव प्रत्यर्पणं विस्मृतवान् स्यात् इति। अतः मौनेन पुनः 1 रूप्यकम् अयच्छम्। पुनरपि भवता यदा धनं पृष्टं तदा भवतः विस्मरणशीलतां निन्दन् अहम् 1 रूप्यकम् अयच्छम्। तदा मयि कुतूहलम् उत्पन्ना यत् भवान् कियत्कालपर्यन्तं मत्तः पूर्वतनऋणत्वेन 1 रूप्यकं प्राप्नुयात् इति द्रष्टव्यम्। अतः भवता यदा पृष्टं तदा सर्वदा प्रतिवचनं विना धनं दत्तं, किन्तु मया अद्य मम सहसा समाप्ता इत्यवदत्। अतः मया विरोधः कृतः। तत् श्रुत्वा गणेशः हसन् अवदत्, प्रथमवारं भवान् धनं यत् अयच्छत् तत् मया विस्मृतमासम्, अतः द्वितीयवारम् अपृच्छम् इत्यवदत्। किन्तु धनस्वीकरणसमये एव भवतः मुखस्य दर्शनात् एव मया ज्ञातं यत् अहं विस्मृत्य द्वितीयवारम् अपृच्छम् इति। अग्रिमसप्ताहे यदा भवान् आगतं तदा भवतः प्रक्रियां ज्ञातुमेव अहं बुद्ध्या पुनः धनम् अपृच्छम्, किन्तु भवान् प्रश्नं विना पुनः धनं दत्तम्। एतद् दृष्टवतः मम आश्चर्यम् अभवत्। अहं ज्ञातं यत् भवान् सङ्कोचवशात् एव किमपि अनुक्त्वा 1 रूप्यकं दत्त्वा गच्छन् अस्ति इति। तद् दृष्ट्वा मयि कोपादि प्रतिक्रियां भवतु इति विलक्षणा इच्छा उत्पन्ना। दुष्टकुतूहलस्य कारणातः मया भवते महत् कष्टं दत्तं, तदर्थं क्षमां प्रार्थये। भवद्धनं मत्समीपे सुरक्षितया अस्ति इत्युक्त्वा गणेशः तस्य गृहस्य अन्ततः गत्वा 1 धनस्यूतम् आनीतवान्। तं स्यूतं वीरभद्राय दत्त्वा अवदत्, धनस्य दाने स्वीकरणे च मित्रबान्धवादिसम्बन्धाः मनसि न स्थापनीयाः। सङ्कोचं विना धनं प्राप्तव्यं दातव्यं च। अतः एव महद्भिः विद्वद्भिः कथ्यन्ते। धनधान्यप्रयोगेषु विद्यासङ्ग्रहणेषु च आहारे व्यवहारे च त्यक्तलज्ज सुखी भवेत् इति कथ्यन्ते ते। अतः एव अहं भवतः सङ्कोचशीलतां निवारयितुम् एव अहम् एवं कृतं। कृपया क्षन्तव्यः माम् इति अवदत् सः। कथा समाप्ता। न किञ्चन शिवादन्यं न किञ्चन शिवात् परं। नमस्काराः।